श्रीसत्यध्यानतीर्थाष्टकम् सत्यज्ञानकराब्जोत्थान् सत्यप्रज्ञोपदेशकान् सत्यध्यानमुनीन् वन्दे शास्त्रार्थज्ञानसिद्धये शास्त्रप्रवचनासक्तान् सदा विद्यार्थिवत्सलान् सत्यध्यानमुनीन् वन्दे शास्त्रव्याख्यानसिद्धये प्रतिवादीभपञ्चास्यान् मध्वसिद्धान्तदीपकान् सत्यध्यानमुनीन् वन्दे वादकौशलसिद्धये सूत्रभेदपरत्वस्य साधकान् ग्रन्थतो भुवि सत्यध्यानमुनीन् वन्दे सूत्रनैजार्थवित्तये जीवेशभेदपरतां श्रुतेः साधयतो मुहुः सत्यध्यानमुनीन् वन्दे श्रौततात्पर्यवित्तये गीताप्रतिपदार्थानां सङ्ग्रहं तन्वतो मुदा सत्यध्यानमुनीन् वन्दे गीतार्थज्ञानसिद्धये चन्द्रिकामण्डनद्वारा व्यासराजोक्तसाधकान् सत्यध्यानमुनीन् वन्दे चन्द्रिकाज्ञानसिद्धये हेमतारान्नवित्तादिदानशौण्डांश्च सत्यध्यानमुनीन् वन्दे त्वौदार्यगुणसिद्धये सत्यात्मयतिना प्रोक्तम् सत्यध्यानाष्टकम् त्विदम् यः पठेच्छृणुयाद्वापि सिद्धिः सर्वापि तस्य हि इति श्रीसत्यात्मतीर्थश्रीपादविरचितम् श्रीसत्यध्यानतीर्थाष्टकम्।